मौनम हाँ जी सुप्रभातम सुप्रभातम कथम सन्ति सम्यक् सन्ति कथम सन्ति वयम् एकं गीतं गायामः किं गीतं गीतं नाम इदमस्ति सम्यक् उपविशतु हाँ जी बोलिए मृदपि च चन्दनमस्मिन् देशे मृदपि च चन्दनमस्मिन् देशे मृदपि च चन्दनमस्मिन् देशे ग्रामो ग्रामः सिद्धवनम् ग्रामो ग्रामः सिद्धवनम् यत्र च बालाः देवी स्वरूपा बालाः सर्वे श्रीरामः बालाः सर्वे श्रीरामः मृदपि च चन्दनमस्मिन् देशे मृदपि च चन्दनमस्मिन् देशे ग्रामो ग्रामः सिद्धवनम् यत्र च बालाः देवी स्वरूपा बालाः सर्वे श्रीरामः बालाः सर्वे श्रीरामः यत्र हि नैव स्वदेह विमोहा यत्र हि नैव स्वदेह विमोहा युद्धरतानां वीराणां युद्धरतानां वीराणां यत्र हि कृषकः कार्यरतासन् यत्र हि कृषकः कार्यरतासन् पश्यति जीवन साफल्यम् पश्यति जीवन साफल्यम् जीवन लक्ष्यम नहीं धन पदवी जीवन लक्ष्यम नहीं धन पदवी यत्र च पर शिव पद सेवा यत्र च पर शिव पद सेवा यत्र च बालाः देवी स्वरूपा बालाः सर्वे श्रीरामः बालाः सर्वे श्रीरामः बालाः सर्वे श्रीरामः सुरस सुबोधा विश्वमनोजा ललिता हृद्या रमणीया अमृतवाणी संस्कृत भाषा अमृतवाणी संस्कृत भाषा नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना वयम् 1 मिनट में शीघ्रम् इदं गीतं लिखामः पश्चात् कक्षां प्रारम्भं कुर्मः शीघ्रं शीघ्रं लिखामः हाँ जी बालिका शीघ्रं दृष्ट्वा जल्दी जल्दी लिखामः मौनम् एषा वदति आं महोदय यस् सर् लिखामि एवं विचिन्त्य न दृश्यते हाँ पश्यतु लेखनं करोतु शीघ्रम्
आम आम शीघ्रं शीघ्रं लिखामः जल्दी जल्दी पूरा न अस्ति बस 3 लाइन तो अस्ति पंक्तित्रयं केवलं चत्वारि मृदपि च चन्दनमस्मिन् देशे ग्रामो ग्रामः सिद्धवनं यत्र च बालाः देवी स्वरूपा बालाः सर्वे श्रीराम बालाः सर्वे श्रीरामः हरिमन्दिरमिदमखिल शरीरं जनशक्ति जनसेवायै हरिमन्दिरमिदमखिल शरीरं धनशक्ति जनसेवायै यत्र च क्रीडायै वनराजः धेनुर्माता परम शिवा नित्यं प्रातः ॐ गुणगानं नित्यं प्रातः ॐ गुणगानं दीपनुतिः खलु शत्रुपरा यत्र च बालाः देवी स्वरूपा बालाः सर्वे श्रीरामः बालाः सर्वे श्रीरामः किं अत्र अस्तु ग्रामो ग्रामः सिद्धवनं सि आदद्ध सिद्धवनं अत्र लिखन्तु इतः दृष्ट्वा अत्र करोतु हाँ अत्र दर्शयतु अत्र दर्शयतु अभवत् लिखितवन्तः वा अग्रे श्रामः पाठ्यक्रमम् अनुगुणं भाग्यविधायिनि चार्जित कर्म यत्र श्रमः श्रियमर्जयति त्यागधनानां तपोनिधीनां गाथां गायति कविवाणी गाथां गायति कविवाणी गंगाजलमिव नित्यनिर्मलं गंगाजलमिव नित्यनिर्मलं जानं संसति अतिवाणी यत्र च बालाः देवी स्वरूपा बालाः सर्वे श्रीरामः बालाः सर्वे श्रीरामः यत्र हि नैव स्वदेह विमोहा युद्धरतानां वीराणां यत्र हि कृषकः कार्यरता सन् पश्यति जीवन साफल्यं जीवन लक्ष्यं नहि धन पदवी जीवन लक्ष्यं नहि धन पदवी यत्र च परशिव पद सेवा यत्र च बालाः देवी स्वरूपा बालाः सर्वे श्रीरामः बालाः सर्वे श्रीरामः अभवत् लिखितवन्तः अस्तु हाँ जी भवतां गृहकार्यं कुत्र अस्ति उपरि एवं कृत्वा दर्शयन्तु गृहकार्यं चतुर्थे विभक्ति योजनीया आसीत् अनीशा कुत्र अस्ति एवं सर्वे पुनः एकवारं दर्शयन्तु सीता सीतायै गीता गीतायै ममता ममतायै पुनः नायकः धावकः तो नायकाय धावकाय तथा करणीयमस्ति शिक्षकः शिक्षकाय न कृतवती किमर्थं गायकः गायकाय आय करणीयमस्ति गायकाय दर्शयतु हाँ अत्र अस्ति बालकः बालकाय विसर्गः न भविष्यति बालकः बालकाय यात्रिका यात्रिकाय लता लतायै आस्ति तर्हि यै
लता लताये, ललिताये, गुड़ियाये, सीताये। उत्तमम्। अत्र केवलं लता न भविष्यति, लताये भविष्यति। गायिका गायिकाये। आनयतु शीघ्रं। हाँ, चिंता नास्ति, पश्चात् स्वीकरोतु। हाँ जी, अत्र वयं पश्यामः। बस् त्यजतु। सुधाखण्ड किं? सुधाखण्ड। शिक्षकः कः? शिक्षकः कः? सुधाखण्ड किं? सुधाखण्ड। हरितफलकं किं? हरितफलकं। शिक्षकः सुधाखण्डेन लिखति। शिक्षकः सुधाखण्डेन लिखति। केन लिखति? सुधाखण्डेन। केन लिखति? शिक्षकः केन लिखति? लिखति। बालिका बालिका मार्जनी। बालिका मार्जनी। बालिका मार्जन्या क्रीडति खेलति। बालिका मार्जन्या खेलति। आदर्शः आदर्शः लेखन्या लिखति। लेखन्या लिखति। प्रथमे वयं पुल्लिङ्गस्य अभ्यासं कुर्मः, पश्चात् अग्रिमे सरामः। यथा शिक्षकः सुधाखण्डः सुधाखण्डेन छात्रः छात्रेण। भवन्तः एन एन वदन्तु। प्रथमे पुल्लिङ्गस्य अभ्यासं कुर्मः, पश्चात् स्त्रीलिङ्गस्य। यथा छात्रः छात्रेण, बालकः बालकेन, गायकः उच्चै वदनीयम्। व्याधः व्याधेन, धीवरः धीवरेण, कृषकः देवः देवेन, मानवः मानवेन, मानवः मानवेन, पुरुषः पुरुषेण। बहुत बढ़िया, उत्तमम्। बालकः बालकेन, किशोरः किशोरेण, तरुणः तरुणेन, वृद्धः वृद्धेन, अंधः अंधेन, काणः काणेन, खंजः खंजेन। खंजः उसका पैर टूटा अस्ति, टुट्टितम् अस्ति, सः खंजः अस्ति। और काणः बधिरः बधिरेण। उत्तमम्। बधिरेण। अस्तु। गायकः गायकेन, नायकः नायकेन, पाचकः पाचकेन, पाठकः लेखकः लेखकेन, लेखकः लेखकेन, धावकः धावकेन, चालकः पाचकः पाचकेन, ज्येष्ठः ज्येष्ठेन, ज्येष्ठः कनिष्ठः कनिष्ठेन, ज्येष्ठः कनिष्ठः कनिष्ठेन, ज्येष्ठेन कनिष्ठेन, श्रेष्ठः श्रेष्ठेन, अग्रजः अग्रजेन। यदि किसी का भाई अग्रज ज्येष्ठ है, बड़ा है, तो उसको बोलेंगे अग्रजा की मदामा। और बहन बड़ी है तो की मदामा अग्रजा की मदामा अग्रजा। अग्रजः अग्रजा। ठीक है। तर्हि अत्र अग्रजा अस्ति, तर्हि अत्र तृतीया विभक्ति योजयामः। अत्र पश्यन्तु, अग्रजः अग्रजेन। अस्तु। द्वारपालकः द्वारपालकेन, गोपालकः गोपालकेन, हस्तिपालकः हस्तिपालक, उद्यानपालकेन उद्यानपालकेन। उत्तमम्। सम्प्रति लौहकारः लौहकारः मतलब लोहारेण। लौहकारः लौहकारेण, कुंभकारः कुंभकारेण, कुंभकारः स्वर्णकारः
स्वर्णकारेण मूर्तिकारः चित्रकारः चित्रकारः चित्रकारेण चित्रकारः चित्रकारेण मालाकारः मालाकारेण मालाकारः मूर्तिकारः मूर्तिकारेण उत्तमम् सम्प्रति अस्माभिः अभ्यासः कृतः यथा छात्रः छात्रेण सुधाखंड सुधाखंडेन एवं एन मतलब के द्वारा ठीक है। अधुना अम जिसके अंत में भविष्यति यथा तर्हि वयं योजयामः एन किं योजयामः एन किं योजयामः और जिस शब्द के अंत में भविष्यति उसके अंत में भी एन योजयामः किं योजयामः एन अस्तु और जिसके अंत में भविष्यति तत्र किं योजयामः या अया अया जिसके अंत में भी ई भविष्यति बड़ी तत्रापि अया हे भाषणं मास्तु मौनम् अत्र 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 ध्यान यथा अत्र पश्यामः वदन्तु व्यजनं भोजनं अन्नं वातायनं द्वारं पुष्पं पत्रं तृणं आसनं किम् आसनं पुस्तकं फलकं अस्तु तर्हि सोपानेन द्वारेण वातायनं पत्रं पुष्पं फलं जलं तृणं क्रीडनकं खिलौना क्रीडनकं खिलौना तर्हि क्रीडनकं क्रीडनकेन अस्तु वस्त्रं वस्त्रेण भोजनेन कुदालः कुदालेन लवित्रं हस्वा येन वयं धान्यं घास क्रीडनं कर्तयामः लवित्रं किं वदामः लवित्रं तर्हि लवित्रेण अस्तु तर्हि इदं भवति एन युज्यामः यत्र जिसके अंत में किं भवति उसको लिखेंगे अभी हाँ जी शीघ्रं पुनः एक बार शीघ्रं वदामः फेनकं वस्त्र फेनकं मतलब कपड़े धोने वाला साबुन स्नान फेनकं मतलब नहाने वाला शैम्पू साबुन जो भी कुछ है यत्किमपि अस्तु सुफेनकं मतलब जो कपड़े धुलते हैं ना अधिक फेन आता है तत् हाँ फेनकं सरफ भविष्यति अथवा सुफेनकं जो दूसरा साबुन अधिक फेन आता है हाँ शीघ्रं वदामः फेनकं स्नान फेनकेन वस्त्र फेनकं सुफेनकं तिलकं पदकं स्वर्ण पदकं मतलब गोल्ड मेडल स्वर्ण पदकं पुनः अत्र
कटिसूत्रम कटिसूत्रम बेल्ट, कटिसूत्रम है बेल्ट। अंगुलीयकम मतलब अंगूठी, अंगुलीयकम कसे पास असते? पेपर गिरते उसको अंगुलीयकम, अंगुलीयकम मतलब हाँ हाँ तर्हि शीघ्रं शीघ्रं वयम् अभ्यासं कुर्मः। अब सम्प्रति ईकारान्तं यथा द्रोणी द्रोण्या द्रोणी द्रोण्या लेखनी लेखन्या लेखनी अंकनी कर्तरी कटी घटी नटी नर्तकी गर्भिणी गर्भिणी राज्ञी राज्या तरुणी वेणी बालिकानां चोटी भवति उसको वेणी वदामः। किं वदामः? वेणी। अस्माकं शिखा अस्ति शिखा, बालिकानाम् अस्ति शिखा और बालिकानां चोटी भवति उसको बोलते हैं वेणी। किं वदामः? वेणी। तर्हि वेणी वेण्या वेणी वेण्या उत्तमम्। तर्जनी हस्तम् उपरि कुर्वन्तु, तर्जनी अङ्गुली सर्वे उपरि कुर्वन्तु। आदर्शः रेयांशः अयं लड्डू सत्यप्रकाशः उत्तमम्। तर्जनी अङ्गुली उपरि करोतु। एवं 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 तर्जनी हाँ तर्हि तर्जनी तर्जन्या तर्जन्या चपेटयति तर्जन्या चपेटयति अस्तु तर्जन्या। अग्रे नाड़ी नाड्या स्त्री स्त्र्या महिषी महिष्या मयूरी मयूर्या कुक्कुटी कुक्कुट्या कुतिया नहीं कुक्कुट्या। अस्तु कादम्बरी कादम्बर्या कदम का पेड़ भवति न तत् कादम्बरी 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 हाँ कादम्बर्या। काशी काश्या काशी द्रोणी द्रोण्या नदी नद्या नदिया नहीं नद्या घटी घट्या घटिया नहीं घट्या घट्या। तर्हि दूरवाणी चलवाणी आकाशवाणी आकाशवाणी रेडियो हाँ जी। जंगम वाणी स्क्रीन टच मोबाइल जंगम वाणी है हाँ। वैसे किसी उसको बोलेंगे दूरवाणी आज स्क्रीन टच मोबाइल अस्ति तर्हि हाँ तत्र अस्ति न हम अन्विषन् अस्मि। जंगम वाणी है जंगम वाण्या उत्तमम्। स्थिर दूरवाणी जो टेलीफोन प्राचीन काल में बहुत हाँ टेलीफोन प्राचीन काल में होता था, रुपए डालते थे और हाँ एक मिनट के लिए कॉल करते थे। तब बहुत ही स्थिर दूरवाणी मतलब वो स्थिर है, उसको इधर उधर लेके नहीं जा सकते। और ये चल दूरवाणी अथवा जंगम वाणी एक तर्हि यस्य अन्ते इ अस्ति तर्हि वयं योजयामः अया किं योजयामः आ अस्ति तर्हि आ वाले का अभ्यास करना परम वही हम देखें लाइन पर है हाँ चल झूठ बोलता है हाँ शीघ्रम। गायकः गायकेन और गायिका गायिकया लता लतया गीता गीतया सीता सीतया उसमें आने जोड़ना सीता सीतया गीता ममता सीमा सीमया सीमया गुड़िया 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 महिला महिलया महिला महिलया
हाँ, पाचिका पाचिकया, धाविका गायिका गायिकया, गायिका नायिका नायिकया। अत्र तृतीया विभक्ति अस्ति उसके द्वारा। नायिकया गायिकया गीतम गीयते, मतलब गायिका के द्वारा गीत गाया जाता है। धाविकया धावनम क्रियते, धाविकया धावनम क्रियते। पाचिका पाचिकया भोजनम पच्यते। एक बार हम सूत्रम लिखा मत शीघ्रम, जल्दी जल्दी एकदम न लिखो। अच्छा भवन्तः पश्यामि शीघ्रम शीघ्रम लिखा मत। छोटा ही बनाया तो भैया बड़ा ही नहीं है तो मौनम मौनम। हाँ, आदित्यः आदित्यः, जलेश्वरः लिखन्तु शीघ्रं। अभवत् लड्डू अनुप्रिया पेंसिल न दे, स्वीकृत लेखनी स्वीकृत ये तस्याः पार्श्वे अस्ति। तत् कुत्र अस्ति? कॉपी कॉपी कुत्र अस्ति? सञ्चिका सञ्चिका कहाँ अस्ति? कहाँ नास्ति? अस्तु चिन्ता अस्तु चिन्ता नास्ति। एषः आनन्दं स्वीकर्तुं आगतः। हाँ, लिख लिए सभी? लिखितवन्तः? अस्तु तर्हि अग्रे सरामः। अत्र पश्यामः लिखितवन्तः सम्प्रति नूतनं पठामः। यदि तर्हि वदन्तु यदि तर्हि यदि तर्हि यदि तर्हि यदा तदा यदा तदा यथा ये नूतनमस्ति यथा तथा यथा तथा शीघ्र लिखन्तु। हाँ उसके पास में पार्श्व लिखन्तु बाद पाठनम। हाँ मौनम ऐसा स्मृति स्मृति लिखितवती। केवलम असत्यम। हाँ जी शीघ्रं लिखामः।
भैया अभवत न चिंता नास्ति। मौनम। अत्र पश्यामः वयं यदि परन्तु यदि तर्हि यदि तर्हि यदि बुद्धि अस्ति तर्हि प्रयोगः करोतु। यदि सुधाखण्डः अस्ति तर्हि लिखतु। यदि वस्त्रम् अस्ति तर्हि धारयतु। यदि नेत्रम् अस्ति तर्हि पश्यतु। नेत्रं पश्यतु। मुखम् अस्ति यदि मुखम् अस्ति तर्हि वदतु। यदि मुखम् अस्ति तर्हि यदि घटी अस्ति तर्हि समयं वदतु। समयं वदतु। यदि केशः अस्ति तर्हि केशं सम्यक् करोतु। यदि खल्वाटः अस्ति तर्हि कंकतं न करणीयम्। यदि गंजा अस्ति तर्हि कंगी मा करोतु। मा करोतु मतलब नहीं करना है। न करोतु मा करोतु। यदि तर्हि यदि आसनम् अस्ति तर्हि उपविशतु। यदि संचिका अस्ति तर्हि लिखतु। यदि लेखनी अस्ति तर्हि लिखतु। यदि तर्हि यदि भवन्तः एकमेकं वाक्यं वदन्ति। यदि तर्हि जैसे यदि पुस्तकम् अस्ति पठतु। यदि पुस्तकम् अस्ति तर्हि पठतु। यदि नेत्रम् अस्ति तर्हि पश्यतु। यदि तर्हि के वदन्ति। यदि तर्हि यदि मुखम् अस्ति तर्हि भाषणं करोतु। भवती वदतु। यदि नेत्रम् अस्ति तर्हि पश्यतु। यदि नेत्रम् अस्ति तर्हि यदि नासिका अस्ति तर्हि जिघ्रणं करोतु। पुनः अत्र पश्यामः यदि तर्हि। ठीक है। यदि तर्हि मतलब तस्य अभवत् जब तब। अगले पश्यामः यदा तदा। यदा तदा। यदा अहं गच्छामि तदा भवन्तः गच्छन्ति। यदा अहं गच्छामि तदा भवन्तः गच्छन्ति। यदा अहम् आगच्छामि तदा भवन्तः आगच्छन्ति। यदा अहं लिखामि तदा भवन्तः लिखन्ति। यदा अहं गायामि अब आप लोग बोलेंगे तदा भवन्तः गायन्ति। तदा भवन्तः गायन्ति या ऐसे बोलेंगे तदा वयं गायामः। केवलम बोलना है तदा वयं। ठीक है। उस बाद में बोलना जैसे यदा अहम आगच्छामि बोलिए तदा वयम आगच्छामः। बोलिए यदा अहम लिखामि तदा वयम लिखामः। यदा अहम हसामि तदा वयम हसामः। यदा अहम गायामि तदा वयम गायामः।
यदा अहं खेलामि तदा वयं खेलामः खेलामि खेलामः खेलामि गायामि परन्तु शीघ्रम् उच्चैः उच्चैः गायामि गायामः धावामि धावामः वदामि वदामः वदामि गच्छामि गच्छामः आगच्छामि आगच्छामः नयामि नयामः स्वीकरोमि स्वीकुर्मः अस्तु अग्रे यथा तथा यथा तथा रेयांसः यथा तथा शिखा शिखा भवती अस्ति और ऐसा का शिखा ऐसा ऐसा गोलक आकृति अस्तु हाँ गोलक भवति नेत्र के मध्य में गोलक गोलक अथवा छोटा वाला वो भवति किमामि बैंक छोटा वाला बैंक लघु मिट्टी का बैंक तो गुल्लक बदाम हाँ परंतु यथा तथा यथा लड्डू अस्ति तथा आदर्शः नास्ति यथा रविरौषणः अस्ति तथा आदित्यः नास्ति यथा यथा अभिराजः अस्ति यथा अभिराजः अस्ति तथा जलेश्वरः नास्ति तथा जलेश्वरः यथा श्वेता अस्ति तथा सीता नास्ति दोनों में फर्क है ना यथा तथा यथा अच्छा भवन्तः एकम एकम वाक्यं वदन्ति वा बोलेंगे यथा दिव्यांशु अस्ति तथा अनिश राजः नास्ति यथा तथा यथा कीर्ति अस्ति तथा स्मृति नास्ति यथा प्रवृत्ति अस्ति तथा आरुषि नास्ति यथा अनुप्रिया अस्ति तथा आरुषि नास्ति यथा तथा समझ में आगतम् यथा रेयांसः अस्ति तथा शिखा नास्ति शिखा नास्ति हाँ पुनः एक बार हम वयम मिलित्वा वदामः एकम एकम वाक्यं बोलेंगे आप लोग यथा तथा हाँ भवती वदतु एकम वाक्यं हाँ दो का नाम लेकर के शीघ्र वदतु अच्छा हाँ ये हो भी सकता है कि यथा सीता तथा श्वेता अस्ति ठीक है अब कभी कभी नास्ति भी कभी कभी अस्ति हाँ भवती तथा जलेश्वरः नास्ति अस्तु पहले से चिंतित भवती अस्ति हम इत्थं वदामि हाँ भवती शीघ्रं यथा प्रवृत्ति अस्ति तथा तथा आरुषि नास्ति उत्तमम् हाँ ए अनुप्रिया यथा भवतु यथा तथा यथा तथा हाँ दिव्यांशु यथा तथा भवतु एकं वाक्यं भवतु यथा दो आदमी का नाम लेकर भवतु हाँ यथा श्वेता अस्ति तथा अनुप्रिया नास्ति हाँ यथा आदर्श अस्ति तथा रविरौषणः नास्ति सीता श्वेता वदतु शीघ्रं तो आदमी का नाम लेकर के तथा कृति नास्ति सीता यथा यथा तथा आदित्यः नास्ति उत्तमम् आदित्यः शीघ्रम्
अनिसराज अस्ति तथा आदर्श नास्ति। तथा आदर्शः नास्ति। उत्तमम्। अभिराजः। शीघ्रं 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 वदतु अभिराजः। यथा यथा आदित्यः नास्ति तथा अस्ति। हाँ अस्तु शीघ्रं। हाँ अनिश राजा। यथा तथा जलेश्वर अस्ति यथा आदित्य नास्ति। यथा जलेश्वर अस्ति तथा एषः। हाँ उत्तमं। हाँ भवान्। यथा तथा यथा जलेश्वर नास्ति तथा आदर्श नास्ति। अस्तु समझ में आया तब सम्यक्। यथा तथा वयं शीघ्रं लिखामः सञ्चिकायां। बुद्धि में अभवत् तर्हि कुत्र लिखलिए लिखितवन्तः कदा? ओ भवन्तः बहु ज्येष्ठाः सन्ति। हाँ कुत्र यथा तथा यथा भाषणमास्तु मौन। हाँ उत्तमं मौन। हाँ अत्र पश्यामः पुनः। लिखन्तु लिखन्तु शीघ्रं वयं लिखामः। भाषायाः कति कौशलानि? कानि कानि? श्रवणं पुनः एक बार। भाषायाः कति कौशलानि? कानि कानि? उत्तमम्। गानं नास्ति। गानं पश्चात् में अस्ति। प्रमुखं गानं मुखेन वयं कुर्मः। भाषणं तो भाषण मध्ये आगच्छति। हाँ लिखन्तु यद्यपि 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 तथापि यद्यपि तथापि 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 अस्तु। यद्यपि न दृश्यते। यावत् है मौनम कथम ऐसा प्रयोगम करती अपशब्द। गाली मतलब अपशब्द। हाँ यथा चपेटा चपेटिका बोलते हैं यावत। हाँ जी हाँ उसके नीचे नीचे यावत तावत यावत तावत यावत तावत यावत। हाँ इतना। हाँ यत् तत् यत् तत् यत्र तत्र अच्छा उसका मतलब सर्वे लिखन्तु पश्चात् में गृहे गत्वा। यदि यदि तर्हि यथा तथा यदा तदा। मतलब यदा मतलब जब और तदा मतलब तब एवं। और इदम अस्ति पृथक। नहीं उसका पाँच नहीं लिखना उसका मतलब हिंदी में की हाँ हाँ या बात मूढ़ा बालकः अस्ति
उत्तमः छात्रः अभिराजः उत्तमः सम्यक् उपविशतु वीडियो की तरह मौनं वयम् अस्माकं ध्यानं पठने स्यात् चलचित्रं तत्कृतम् उनको वहाँ से आदित्य उत्तिष्ठतु अत्र आगच्छतु मौनं चिन्ता नास्ति ये देखो जाओ मौनम् अत्र ध्यानम् अस्माकं परन्तु यद्यपि तथापि यद्यपि तथापि जलम् अस्ति तथापि न पिबति यद्यपि नेत्रम् अस्ति तथापि न पश्यति यद्यपि कर्णः अस्ति तथापि न शृणोति यद्यपि बुद्धि अस्ति तथापि सम्यक् न उपविशति हाँ यद्यपि बालक परन्तु यद्यपि तथापि भवतां मनः लगति एकं गीतं गायामः परन्तु चटका चटका रे चटका चिव चिव कूजसि त्वं विहगा चिव चिव कूजसि त्वं विहगा चटका चटका रे चटका चिव चिव कूजसि त्वं विहगा नीडे निवससि सुखे न डयसे खादसि फलानि मधुराणि खादसि फलानि मधुराणि विहरसि विपुले विमले गगने नास्ति जनः खलु वारयिता सम्यक्तया नास्ति जनः खलु वारयिता चटका चटका रे चटका चिव चिव कूजसि त्वं विहगा चिव चिव कूजसि त्वं विहगा अभिनयेन वदामः एकः शृगालः वनं गच्छति एकः शृगालः वनं गच्छति एकः शृगालः वनं गच्छति सः वनं गच्छति मौनम् हाँ तत्र गच्छति सः अत्र गच्छति अग्रे पश्यति सः पृष्ठे पश्यति एकः शृगालः वनं गच्छति सः वनं गच्छति हाँ तर्हि अब एकः शृगालः अस्ति वनं गच्छति तर्हि किं करोति सः वयं पश्यामः पुनः एकवारं शीघ्रं मिलित्वा एकः शृगालः वनं
वनं गच्छति सः वनं गच्छति किं च पश्यति सः किं तपस्यति किं च पश्यति सः सः किं च पश्यति आम्लं द्राक्षाफलम् आम्लं द्राक्षाफलम् सः पश्यति तर्हि मुखे जलम् आगतमस्ति तर्हि किं करोति एकवारम् उत्पतति द्विवारम् उत्पतति त्रिवारम् उत्पतति चतुर्वारम् उत्पतति फलं न लभते फलं न लभते स्वेदः जायते स्वेदः जायते श्रमः जायते सः किं च करोति सः किं च करोति किं च करोति सः किं च करोति किं च करोति सः किं च करोति फलं न लभते आम्लं द्राक्षाफलम् आम्लं द्राक्षाफलम् इतः पलायते इतः पलायते अंगूर खट्टे हैं ऐसा बोल करके हाँ तरी पुनः रामत यावत् तावत् यावत् तावत् यावत् तावत् यत् तत् यत् तत् यत्र तत्र यत्र तत्र हाँ जी अत्र पश्यामः यत्र धूमः अस्ति तत्र अग्नि अस्ति यत्र आतपः अस्ति तत्र सूर्यः अस्ति यत्र पुष्पम् अस्ति तत्र पुष्पवाटिका अस्ति गलत यत्र पुष्पवाटिका अस्ति तत्र पुष्पम् अस्ति यत्र धनस्यूतः अस्ति तत्र धनम् अस्ति यत्र कोशः अस्ति तत्र धनं नास्ति तत्र धनम् अस्ति यत्र कोशः अस्ति तत्र धनम् अस्ति अत्र तत्र यावत् तावत् यावत् कोशः अस्ति तावत् धनं नास्ति यावत् स्थानम् अस्ति तावत् जलं नास्ति यावत् पुष्पम् अस्ति तावत् जयं नास्ति यावत् तावत् यद्यपि तथापि यत् तत् यत्र तत्र यत्र तत्र हाँ वयम् अत्र तृतीया विभक्ति योजयामः यथा पुस्तकम् अस्ति तर्हि पुस्तकेन पुस्तकं नगरं गानं भवनं गृहं गृहेण तृणं पुष्पं जलं फलं व्यजनं वातायनं नगरं नगरेण गृहं गृहेण सम्प्रति आकारान्त
हस्तः हस्तः हस्तेन हस्तेन हस्तः हस्तेन हस्तेन चपेटयति हस्तेन चपेटयति हस्तेन लिखति हस्तेन लिखति हस्तेन हस्तेन पठति हस्तेन पठति आपने किताब लेके चपेटा लगाना है ना चपेटा में केवलम एक्टिंग है चपेटिका करने में केवलम एक्टिंग अभिनय केवलम अभिनय हाँ बताओ पुनः एक बार सादरम समीहताम उच्चै सादरम समीहताम वंदना विधीयताम सादरम समीहताम वंदना विधीयताम श्रद्धया स्वमातृभू समर्चना विधीयताम समर्चना विधीयताम समर्चना विधीयताम आपदो भवन्तु वा आपदो भवन्तु वा विद्युतो लसन्तु वा आपदो भवन्तु वा विद्युतो लसन्तु वा आयुधानि भूरिशोऽपि मस्तके पतन्तु वा मस्तके पतन्तु वा धीरता नहीयतां वीरता विधीयतां धीरता नहीयतां वीरता विधीयतां निर्भयेन चेतसा पदं पुरो निधीयतां प्राणदायिनी इयं प्राणदायिनी इयं त्राणदायिनी इयं शक्ति भक्ति मुक्तिदा शक्ति भक्ति मुक्तिदा शक्ति भक्ति मुक्तिदा सुधा प्रदायिनी इयं सुधा प्रदायिनी इयं एतदीय वन्दने सेवनेभिनन्दने सेवनेभिनन्दने साभिमानमात्मनो साभिमानमात्मनो जीवनं प्रदीयतां सादरं समीहतां वन्दना विधीयतां वन्दना विधीयतां अस्तु अब अद्य वयं गीतद्वयम् अत्र लिखित्वा दर्शयामि भवन्तः सायङ्काले लिखन्तु और सर्वे बालकाः बालिकाः शिखा शिखा स्मृति सम्यक् उपस्थितिः परं सम्यक् उपस्थितिः परं आदर्शः अग्रे आगच्छतु बीच में जाएगा क्या बोल रहे थे सायंकाले अत्र अहं इस्ते दूसरे पे गीतं लिखित्वा अत्र स्थापयामि भवन्तः सञ्चिकायां लिखन्तु एकं गीतं सर्वे एकम् एकं गीतं स्मरन्तु किमपि एकम् एकं गीतम् और सर्वेषां 5-10 दिनाङ्के 15 दिनाङ्को परीक्षा भविष्यति परीक्षा कथं भविष्यति सर्वे बालकाः केचन आगत्य अत्र अनुभवकथनं करिष्यन्ति अनुभव अस्माकं संस्कृतकक्षायाम् अनुभवः किमस्ति और 5-10 दिवस 15 तारीख के बाद वयं 16 या 17 तारीख से किं कुर्मः नहीं या 16 तारीख से प्रातःकालीन 1 घंटा केवलं प्रातःकालीन योगासनं प्रशिक्षणं कुर्मः योगासनं आर्यवीर दल और आर्य वीरांगना दल इति प्रशिक्षणं युद्ध जोड़ो कराटा क्रीडा और योगासनं कुर्मः अधुना सम्प्रति अस्माकं कक्षा सम्पन्ना अस्माकं समयः समाप्तः ठीक है नमो नमः नमो नमः शीघ्रं
हाँ सायंकाले बालकाः नागमिष्यन्ति अस्तु हाँ अपने अपने शीघ्रं शीघ्रं वस्त्रं सञ्चिका स्थापयन्तु नमो नमः सम्प्रति प्रातःकालीने कक्षा अद्य संपन्ना अस्ति भवन्तः दृष्टवन्तः आप सभी ने देखा आप सभी को बहुत बहुत धन्यवाद अस्तु पुनः सायंकाले मिलामः।